जानकीकान्तस्मरणं जय जय राम राम। रामं रामानुजं सीतां भरदं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रियमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं। वाल्मीकिगिरिसम्भूता रामाम्भोनिधिसङ्गता श्रीमद् रामायणी गङ्गा पुनादिभुवनत्रयं। वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को नयाति परां गतिम्। हरये नमः। श्रीगुरुभ्यो नमः। अथ श्रीमद्वाल्मीकिरामायणे बालकाण्डे सप्तमः सर्गः। तस्यामात्यागुणैरासन्निक्ष्वाको सुमहात्मना मन्द्रज्ञाश्चेङ्गितज्ञाश्च नित्यं प्रियहिते रताः। अष्टौ बभूवुर्वीरस्य तस्यामात्या यशस्विनः शुचयश्चानुरक्ताश्च राजकृत्येषु नित्यशः। धृष्टिर्जयन्तो विजयः सुराष्ट्रो राष्ट्रवर्धनः अकोपो धर्मपालश्च सुमन्द्रश्चाष्टमोऽर्थवित्। ऋत्विजौ द्वावभिमतौ तस्यास्तां ऋषिसप्तमौ वसिष्ठो वामदेवश्च मन्त्रिणश्च तथा परे। सुयज्ञोऽप्यथ जाबालिः काश्यपोऽप्यथ गौतमः मार्कण्डेयस्तु दीर्घायुस्तथा कात्यायनो द्विजः। एतैर्ब्रह्मर्षिभिर्नित्यं ऋत्विजस्तस्य पौर्वकाः विद्याविनीदा ह्रीमन्तः कुशला नियतेन्द्रियाः। श्रीमन्तश्च महात्मानः शस्त्रज्ञा दृढविक्रमाः कीर्तिमन्तः प्रणिहिता यथा वचनकारिणः। तेजक्षमायशा प्राप्तास्मितपूर्वाभिभाषिणः क्रोधात् कामार्थहेतोर्वा न ब्रूयुरनृतं वचः। तेषामविदितं किञ्चित् स्वेषु नास्ति परेषु वा क्रियमाणं कृतं वाभिचारेणापि चिकीर्षितं। कुशलाव्यवहारेषु सौहृदेषु परीक्षिताः प्राप्तकालं यथा दण्डं धारयेयुः सुतेष्वपि। कोशसङ्ग्रहणे युक्ता बलस्य च परिग्रहे अहितं चापि पुरुषं न हिंस्युरविदूषकं। वीराश्च नियतोत्साहा राजशास्त्रमनुष्ठिताः शुचिनां रक्षितारश्च नित्यं विषयवासिनां। ब्रह्मक्षत्रमहिंसन्तस्ते कोशं समपूरयन् सुतीक्ष्णदण्डाः सम्प्रेक्ष्य पुरुषस्य बलाबलं। शुचीनामेकबुद्धीनां सर्वेषां सम्प्रजानतां नासीत् पुरे वा राष्ट्रे वा मृषावादी नरः क्वचित्। क्वचिन्नादृष्टस्तत्रासीद् परदाररतिर्नरः प्रशान्तं सर्वमेवासीद् राष्ट्रं पुरवरं च तत्। सुवाससः सुवेशाश्च ते च सर्वे शुचिव्रताः हितार्थाश्च नरेन्द्रस्य जाग्रतो नयचक्षुषा। गुरोर्गुणगृहीताश्च प्रख्याताश्च पराक्रमैः विदेशेष्वभिविज्ञाताः सर्वतो बुद्धिनिश्चयाः। अभितो गुणवन्तश्च न चासन् गुणवर्जिताः सन्धिविग्रहतत्त्वज्ञाः प्रकृत्या सम्पदान्विताः। मन्त्रसंवरणे शक्ता शक्ता सूक्ष्मासु बुद्धिषु नीतिशास्त्रविशेषज्ञा सततं प्रियवादिनः। ईदृशैस्तैरमात्यैश्च राजा दशरथो नखः। उपपन्नो गुणोपेतैरन्वशासद्वसुन्धराम्। आवेक्ष्यमाणश्चारेण प्रजाधर्मेण रक्षयन् प्रजानां पालनं कुर्वन्नधर्मं परिवर्जयन्। विश्रुतस्त्रिषु लोकेषु वदान्यः सत्यसङ्गरः स तत्र पुरुषव्याघ्रशशास पृथिवीमिमां। नाद्यगच्छद्विशिष्टं वा तुल्यं वा शत्रुमात्मनः मित्रावान्नतसामन्तः प्रतापहतकण्टकः। स शशास जगद्राजा दिवि देवपतिर्यथा। तैर्मन्त्रिभिर्मन्त्रहिते निविष्टैर्वृतोऽनुरक्तैः कुशलैः समर्थैः सपार्थिवो दीप्तिमवापयुक्तस्तेजोमयैर्गोभिरिवोदितोऽर्कः। हरि ओं तत्सत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे सप्तमः सर्गः। जानकी जीवनस्मरणं। जय जय राम राम।